अस्य श्रीललिताकवचस्तवरत्नमन्त्रस्य आनन्दभैरवऋषिः अमृतविराट्छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं मम श्री ललिताम्बा प्रासादसिद्ध्यर्थे श्रीललिताकवचस्तवरत्नमन्त्रजपे विनियोगः। ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीं अनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, ऐं करतलकरपृष्ठाभ्यां नमः, ऐं हृदयाय नमः, ह्रीं शिरसे स्वाहा, श्रीं शिखायै षट्, श्रीं कवचाय हुं, हुं नेत्रत्रयाय औषट्, ऐं अस्त्राय फट्, भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानं श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं मञ्चे शिवाकारके कामाक्षीं करुणा रसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। पञ्चपूजां कृत्वा योनिमुद्रां प्रदर्श्य ककराः पातु शीर्षं मे एकारः पालकम्, ईकारः चक्षुषी पातु श्रोत्रे रक्षेल्लकारकः, ह्रीङ्कारः पातु नासाग्रं वक्त्रं वाग्भवसंज्ञिकः, हकारः पातु कण्ठं मे सकारः स्कन्ददेशकम्, ककारो हृदयं पातु हकारो जठरं तथा, लकारो नाभिदेशन्तु ह्रीङ्कारः पातु गुह्यकम्, कामकूटः सदा पातु कटिदेशं ममैव तु, सकारः पातु चोरु मे ककारः पातु जानिनी, लकारः पातु जङ्घे मे ह्रीङ्कारः पातु गुल्फका, शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा, मूलमन्त्रकृतं चैतत्कवचं यो जपेन्नरः प्रत्यहं नियतः प्रातः तस्य लोकावशं वदाः। अस्य श्रीललिताकवचस्तवरत्नमन्त्रस्य आनन्दभैरवऋषिः अमृतविराट्छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता।
ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं मम श्री ललिताम्बा प्रासादसिद्ध्यर्थे श्रीललिता कवचस्तवरत्नमन्त्रजपे विनियोगः। ऐं अङ्गुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। श्रीं मध्यमाभ्यां नमः। श्रीं अनामिकाभ्यां नमः। ह्रीं कनिष्ठिकाभ्यां नमः। ऐं करतलकरपृष्ठाभ्यां नमः। ऐं हृदयाय नमः। ह्रीं शिरसे स्वाहा। श्रीं शिखायै षट्। श्रीं कवचाय हुं। नेत्रत्रयाय औषट्। ऐं अस्त्राय फट्। भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं मञ्चे शिवाकारके कामाक्षीं करुणा रसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। पञ्चपूजां कृत्वा योनिमुद्रां प्रदर्श्य ककराः पातु शीर्षं मे एकारः पालकम्। ईकारः चक्षुषी पातु श्रोत्रे रक्षेल्लकारकः। ह्रीङ्कारः पातु नासाग्रं वक्त्रं वाग्भवसंज्ञिकः। हकारः पातु कण्ठं मे सकारः स्कन्ददेशकम्। ककारो हृदयं पातु हकारो जठरं तथा। लकारो नाभिदेशं तु ह्रीङ्कारः पातु गुह्यकम्। कामकूटः सदा पातु कटिदेशं ममैव तु। सकारः पातु चोरु मे ककारः पातु जानिनी। लकारः पातु जङ्घे मे ह्रीङ्कारः पातु गुल्फका। शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत्कवचं यो जपेन्नरः प्रत्यहं नियतः प्रातः तस्य लोकावशं वदाः। अस्य श्रीललिताकवचस्तवरत्नमन्त्रस्य आनन्दभैरवऋषिः अमृतविराट्छन्दः। श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं मम श्री ललिताम्बा प्रासादसिद्ध्यर्थे श्रीललिता कवचस्तवरत्नमन्त्रजपे विनियोगः।
ऐं अङ्गुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। श्रीं मध्यमाभ्यां नमः। श्रीं अनामिकाभ्यां नमः। ह्रीं कनिष्ठिकाभ्यां नमः। ऐं करतलकरपृष्ठाभ्यां नमः। ऐं हृदयाय नमः। ह्रीं शिरसे स्वाहा। श्रीं शिखायै वषट्। श्रीं कवचाय हुं। हुं नेत्रत्रयाय औषट्। ऐं अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं मञ्चे शिवाकारके कामाक्षीं करुणा रसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। पञ्चपूजां कृत्वा योनिमुद्रां प्रदर्श्य ककराः पातु शीर्षं मे एकारः पालकम्। ईकारः चक्षुषी पातु श्रोत्रे रक्षेल्लकारकः। ह्रीङ्कारः पातु नासाग्रं वक्त्रं वाग्भवसंज्ञिकः। हकारः पातु कण्ठं मे सकारः स्कन्ददेशकम्। ककारो हृदयं पातु हकारो जठरं तथा। लकारो नाभिदेशन्तु ह्रीङ्कारः पातु गुह्यकम्। कामकूटः सदा पातु कटिदेशं ममैव तु। सकारः पातु चोरु मे ककारः पातु जानिनी। लकारः पातु जङ्घे मे ह्रीङ्कारः पातु गुल्फका। शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत्कवचं यो जपेन्नरः प्रत्यहं नियतः प्रातः तस्य लोकावशं वदाः। अस्य श्रीललिताकवचस्तवरत्नमन्त्रस्य आनन्दभैरवऋषिः अमृतविराट्छन्दः। श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं मम श्री ललिताम्बा प्रासादसिद्ध्यर्थे श्रीललिताकवचस्तवरत्नमन्त्रजपे विनियोगः। ऐं अङ्गुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। श्रीं मध्यमाभ्यां नमः। श्रीं
अनामिकाभ्यां नमः। ह्रीं कनिष्ठिकाभ्यां नमः। ऐं करतलकरपृष्ठाभ्यां नमः। ऐं हृदयाय नमः। ह्रीं शिरसे स्वाहा। श्रीं शिखायै वषट्। श्रीं कवचाय हुं। हुं नेत्रत्रयाय औषट्। ऐं अस्त्राय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम् श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं मञ्चे शिवाकारके कामाक्षीं करुणा रसार्णवमयीं कामेश्वराङ्कस्थितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। पञ्चपूजां कृत्वा योनिमुद्रां प्रदर्श्य ककराः पातु शीर्षं मे एकारः पालकम्। ईकारः चक्षुषी पातु श्रोत्रे रक्षेल्लकारकः। ह्रीङ्कारः पातु नासाग्रं वक्त्रं वाग्भवसंज्ञिकः। हकारः पातु कण्ठं मे सकारः स्कन्ददेशकम्। ककारो हृदयं पातु हकारो जठरं तथा। लकारो नाभिदेशन्तु ह्रीङ्कारः पातु गुह्यकम्। कामकूटः सदा पातु कटिदेशं ममैव तु। सकारः पातु चोरु मे ककारः पातु जानिनी। लकारः पातु जङ्घे मे ह्रीङ्कारः पातु गुल्फका। शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा। मूलमन्त्रकृतं चैतत्कवचं यो जपेन्नरः प्रत्यहं नियतः प्रातः तस्य लोकावशं वदाः।